सदेन बाणैः प्रसभं निबादितैश्चू चकारनादं गणनादनिश्वनः समुद्भपादाशु नभः मारुतिर्भुजोरुवीक्षबन घोरदर्शनः समुद्भदन्तं समभिद्रवद्बली स राक्षसानं प्रवरप्रदाभवान् रतिश्रेष्ठतमः किरञ्जर्श्रै वयोधर शैलमिवाश्मवृष्टिभिः सदाञ्चरांस्तस्य विमोक्षयन् कभिश्चचार वीरपदिवायुषेविते सारन्दरे मारुतविनिष्पतन् मनोजवः संयदि चण्डविक्रमः तमार्दबाणाशनमोहवोन्मुखं कमास्तृनन्दं विविधैः शरोद्धमैः अवेक्ष्य दाक्षां बहुमान चक्षुषा जगामचिन्तां च मारुतात्मजः ददशरैर्भिन्नभुजान्धरः कविः कुमारवीर्येण महात्मनः नदन् महाभुजः कर्म विशेषतद्भवित् विचिन्तयामास रणे पराक्रमम्।